हरिः ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 33तमं दिनम्। अत्र अस्मिन् सूत्रे प्लुतप्रगृह्याचनित्यम् इत्यत्र प्लुतसंज्ञकस्य तथा प्रगृह्यसंज्ञकस्य च प्रकृतिभावः भवति इति दृष्टं। तत्र कुत्र प्लुतसंज्ञा भवति अथवा कस्य प्लुतसंज्ञा भवति इत्येतत् दूरात् हुते च इत्यनेन दृष्टम् अस्माभिः। इदानीं प्रगृह्यसंज्ञा कुत्र भवति इति वयं पश्यामः। अस्तु, इदानीं प्रगृह्यम् इति संज्ञा एका संज्ञा वर्तते शास्त्रे। एषा संज्ञा तु तत्र 9 सूत्रैः विधीयमाना भवति। So there are 9 सूत्रम् which prescribe the प्रगृह्य संज्ञा। यत्र यथा वयम् इत् संज्ञायाः हलन्त्यं तथा उपदेश अजनुनासिकी इत्येवं तत्र पुनः 7 सूत्राणि सन्ति इति दृष्टवन्तः। तद्वत् एव प्रगृह्य संज्ञायाः अपि 9 सूत्राणि सन्ति। परन्तु तेषु कानिचन सूत्राणि वैदिकसूत्राणि सन्ति। इत्युक्ते तेषां प्रयोगः केवलं वैदिकशब्दनिर्माणे एव भवति इति कारणेन तानि सूत्राणि इदानीम् अस्माकं लघुसिद्धान्तकौमुद्यां न पठ्यन्ते। परन्तु अवशिष्टानि यत्र यानि सूत्राणि लोके अपि प्रयुज्यन्ते तानि सूत्राणि वयं पठामः। तथा तत्र 9 सूत्रेषु 5 सूत्राणि लोके अपि भवन्ति इति कारणेन एतानि 5 सूत्राणि अपि वयं क्रमशः पठामः। अतः एतैः 5 सूत्रैः अपि तत्र प्रगृह्यसंज्ञा विधीयते। यदि प्रगृह्यसंज्ञा भवति तदानीं तत्र प्लुतप्रगृह्य आचिनित्यम् इत्यनेन तत्र प्रकृतिभावः भवति। एतद् ज्ञातव्यम्। इदानीं प्रथमं सूत्रं स्वीकुर्मः। ईदूदे द्विवचनं प्रगृह्यम् इति प्रथमं सूत्रम्। अत्र विवरणं कथं दीयते इति चेत् ईद् ऊद् एद् द्विवचनं प्रगृह्यम्। अत्र ईदूदेद् इति कः अर्थः इत्यस्य अत्र ईदन्तम् ऊदन्तम् एदन्तम् अत्र यत्किमपि रूपं भवति तद् रूपं यदि ईदन्तं भवति ऊदन्तं भवति तथा एदन्तं भवति। अत्र ईदन्तम् इत्युक्ते ईत् अन्ते यस्य तद् ईदन्तम् इत्युक्ते ईत् इति अन्ते अस्ति। अत्र ईत् इत्यत्र तपरस्तत्कालस्य इत्यनेन तपरकरणं कृतम्। अतः ईकारः एव तत्र गृह्यते। अतः यस्य शब्दरूपस्य अन्ते ईकारः वर्तते तत् शब्दरूपम् ईदन्तम्। यस्य पदस्य अन्ते दीर्घैकारः वर्तते अथवा पदस्य इति न वदामि, शब्दरूपस्य अन्ते ईकारः वर्तते तत् शब्दरूपम् ईदन्तं। तथा ऊकारः वर्तते चेत् ऊदन्तम्, एकारः वर्तते चेत् एदन्तम्। अग्रे द्विवचनम् इत्येतत् पदं तु ईदूदेद् इत्यस्य विशेषणं भवति। अतः तत् शब्दरूपम् ईदन्तमपि भवेत् तथा द्विवचनान्तं रूपमपि भवेत् इति तत्र अर्थः। प्रगृह्यम् इति संज्ञा भवति। यदा यत्र शब्दरूपम् ईदन्तं भवति तथा द्विवचनान्तं भवति तादृशशब्दरूपं प्रगृह्यसंज्ञकं भवति इति अर्थः। सरलः विषयः एव। यदि शब्दरूपम् अस्ति, शब्दरूपस्य अन्ते ईकारः अस्ति, तद्वत् एव तत् शब्दरूपं द्विवचने अस्ति चेत् तर्हि तत् शब्दरूपं प्रगृह्यं भवति। सरलः अर्थः। इदानीम् अत्र उदाहरणमेकं पश्यामः। इदानीम् अस्माभिः चिन्तनीयं कुत्र कुत्र द्विवचनान्तं रूपं भवति यत्र रूपस्य अन्ते ईकारः ऊकारः एकारः दृश्यते इति। इदानीं रामशब्दं स्वीकुर्मः चेत् रामः रामौ रामाः रामः रामौ रामं रामौ रामान्। तत्र रामौ इति द्विवचनान्तं रूपं तत्र औकारः दृश्यते। पुनः तत्र अग्रे चरामः, तृतीयविभक्तिं गच्छामः, तत्र रामाभ्यां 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 रामयोः रामयोः। तत्र रामाभ्यां
तत्र मकारः एव अन्ते भवति, ईकारः नास्ति। पुनः रामयोः तत्रापि विसर्गः अस्ति, पुनः ओकारः विसर्गः अस्ति, ईकारः वा ऊकारः वा एकारः वा नास्ति। पुनः रामौ तत्रापि ईकारः ओकारः एकारः वा नास्ति। तद्वत् यदि वयं इकारान्त शब्दं स्वीकुर्मः चेत् हरि इति शब्दं स्वीकुर्मः चेत् तत्र हरिः हरि हरयः तत्र द्विवचनं रूपं किम् अस्ति, हरि इति ईकारान्तं वर्तते। अतः हरि इति ईकारान्तं शब्दं स्वीकुर्मः चेत् तत्र तद् रूपम् ईकारान्तमपि अस्ति, तद्वतेव द्विवचनान्तं रूपमपि अस्ति। हरिः हरि हरयः तत्र हरि इति द्विवचनं। पुनः अन्य हरिशब्दरूपाणि पश्यामः चेत् द्विवचने तत्र पुनः अन्यत्रापि तत्र ईकारः वा ऊकारः वा एकारः वा न भवति। अत्र हरि इत्यत्र प्रथमाविभक्तौ तथा द्वितीयाविभक्तौ यद् द्विवचनं रूपम् अस्ति तत्रैव ईकारः दृश्यते। अतः तदेव रूपं तद् रूपं प्रगृह्यं भवति। अतः हरिः हरि हरयः तत्र हरि इति प्रगृह्यं। पुनः हरिं हरि हरीन् तत्र पुनः द्विवचनं रूपं तत्र हरि इति प्रगृह्यं भवति। इदानीं पुनः उदाहरणं तत्र पश्यामः। मति इति स्वीकुर्मः चेत् स्त्रीलिङ्गे मतिः मती मतयः तत्र मति इति ईकारान्तं वर्तते, पुनः द्विवचनमपि वर्तते। अतः मति इति प्रगृह्यं भवति। तत्र पुनः अन्यानि रूपाणि प्रगृह्यानि न सन्ति। अत्र मतिः वा मतयः वा प्रगृह्यं तत्र प्रगृह्यसंज्ञा न भवति। मति इत्यत्र प्रगृह्यसंज्ञा भवति। पुनः द्वितीयाविभक्तौ अपि मति इत्यत्र प्रगृह्यसंज्ञा भवति। पुनः मतिभ्यां तत्र सर्वत्र न भवति। एतत्तु ईदन्तस्य उदाहरणं। पुनः ऊदन्तस्य उदाहरणं किं? गुरुशब्दं स्वीकुर्मः चेत् गुरुः गुरु गुरवः, साधुः साधु साधवः। तत्र गुरु साधु एतत् तत्र प्रथमाविभक्तौ तथा द्वितीयाविभक्तौ च गुरु साधु इति एतत् रूपं भवति। एतद् रूपम् ऊदन्तं भवति, द्विवचनमपि अस्ति इति कारणेन तत्रापि प्रगृह्यसंज्ञा भवति। अतः गुरु साधु एतद् रूपद्वयमपि प्रगृह्यं भवति। पुनः तत्र अग्रे एदन्तस्य उदाहरणं किम् चेत् स्त्रीलिङ्गे सीता शब्दं स्वीकुर्मः चेत् सीता सीते सीताः, सीतां सीते सीताः तत्रापि सीते इति द्विवचनं रूपं भवति। पुनः सीताभ्यां सीतयोः तत्र त्यजामः, सीते इत्येतद् रूपं द्विवचनं अस्ति, तथा एदन्तमपि अस्ति। पुनः नपुंसकलिङ्गे जलवन अकारान्तशब्दं स्वीकुर्मः चेत् तत्रापि वने इति वनं वने वनानि जलं जले जलानि तत्रापि वने जले तदपि तत्र एदन्तं रूपं भवति। अतः तद्रूपमपि प्रगृह्यं भवति। अतः सीते इति प्रगृह्यं, वने इति प्रगृह्यं, गुरु साधु हरि मति एतानि प्रगृह्यानि भवन्ति। इदानीं षष्ठमिति मन्ये कुत्र प्रगृह्यसंज्ञा भवति इति। अत्र किम् उक्तम् अस्ति चेत् अत्र यत्किमपि शब्दरूपं भवतु तस्य अन्ते यदि ईकारः ऊकारः एकारः भवेत् तथा तत् शब्दरूपं द्विवचनान्तम् अथवा द्विवचनरूपं भवेत् इति अत्र उच्यते। अत्र कुत्रापि नामपदस्य अथवा क्रियापदस्य तथा नैव उक्तम्। अतः एतद् नामपदस्य एव न भवति इति न, क्रियापदस्यापि भवितुमर्हति। क्रियापदे कुत्र भवति? उदाहरणं पठति पठतः पठन्ति तत्र पठतः इति द्विवचनरूपं, तत्र पठतः तत्र एकारं वा ईकारः वा ऊकारः वा नास्ति। तथा सर्वत्र द्रष्टव्यं, सर्वत्र लकाररूपेषु कुत्र कुत्र द्विवचने ईकारः ऊकारः वा एकारः वा अस्ति इति द्रष्टव्यं। तथा पश्यामः चेत् आत्मनेपदीरूपेषु लट्लकारे द्विवचनरूपं पश्यामः चेत् वन्दते वन्देते वन्दन्ते, पचते पचेते पचन्ते, गम्यते गम्येते गम्यन्ते। तत्र द्विवचनरूपं पश्यामः चेत् वन्देते पचेते गम्येते, तानि रूपाणि एदन्तानि सन्ति। एदन्तानि अपि सन्ति तथा द्विवचनानि अपि सन्ति। अतः तानि रूपाणि अपि तानि अपि तत्र प्रगृह्यानि भवन्ति। अतः वन्देते इति एकं प्रगृह्यं, पचेते इति प्रगृह्यं, गम्येते इत्येतदपि प्रगृह्यं भवति। अतः एतत्तु नामपदे एव भवति इति न, क्रियापदे अपि यदि ईदन्तम् उदन्तम् एदन्तं दृश्यते तर्हि द्विवचनमपि दृश्यते, तदानीं तद् प्रगृह्यं भवति।
एतद् स्पष्टमिति मन्ये। इदानीं यदि प्रगृह्यसंज्ञा भवति तर्हि तत्र प्लुतप्रगृह्य अचिनित्यम् इत्यनेन तत्र प्रकृतिभावः भवति। उदाहरणं हरि एतौ इत्यत्र हरि एतौ इत्यत्र पुनः ईकारः एकारः अत्र प्रायशः इकोनिचि इत्यनेन यणादेशः स्यात् इति चिन्तयामः, परन्तु अत्र हरि इत्येतत् रूपं प्रगृह्यं वर्तते। पुनः प्लुतप्रगृह्य अचिनित्यम् इत्यनेन तत्र प्रकृतिभावः भवति, अत्र सन्धिः नैव भवति, तेन हरि एतौ इत्येतदेव अन्तिमं रूपं भवति। पुनः तत्र विष्णु इमौ विष्णुः विष्णु विष्णवः तत्र विष्णु इति द्विवचनं रूपम् ऊदन्तं रूपं तेन तत्र प्रगृह्यसंज्ञा भवति, अतः विष्णु इमौ इत्यत्रापि सन्धिः न भवति। पुनः गङ्गे अमु इत्यत्रापि गङ्गा गङ्गे गङ्गाः इत्यत्र गङ्गे इति एदन्तं द्विवचनं, तथा तत्र गङ्गे अमु इत्यत्र प्रकृतिभावः भवति, तत्र सन्धिः न भवति। इदानीम् एकं सूत्रं दृष्टवन्तः तत्र प्रगृह्यसंज्ञा कुत्र भवति इति। तद्वत् एव तत्र अन्यानि 4 सूत्राणि सन्ति। अदसोमात् निपात एकाचनाङ् ओत् सम्बुद्धो शाकल्यस्य एतावनार्षे। तानि 4 सूत्राणि वयम् अग्रिमकक्षायां पश्यामः वयम्। अत्र एतैः सूत्रैः किं भवति, तत्रापि पुनः प्रगृह्यसंज्ञा एव भवति, परन्तु भिन्नभिन्नस्थलेषु एतादृशप्रगृह्यसंज्ञा भवति। तत्र पुनः प्लुतप्रगृह्य अचिनित्यम् इत्यनेन तत्र प्रकृतिभावः भवति, तेन सन्धिः न भवति। एतत् स्मरामः। पुनः अग्रिमकक्षायाम् अन्यानि अवशिष्टानि 4 सूत्राणि अपि वयं पश्यामः। अत्र प्लुतप्रगृह्य अचिनित्यम् इत्येतत् सूत्रम् आरब्धवन्तः। तत्र प्लुतप्रगृह्य इति संज्ञाद्वयं दृश्यते। अत्र प्लुतसंज्ञा कुत्र भवति, अत्र संज्ञाविधायकं सूत्रं तु ऊकालो हच्ह्रस्वदीर्घः प्लुतः अच्ह्रस्वदीर्घप्लुतः इति संज्ञासूत्रं। तत्र पुनः प्लुतः कुत्र भवति चेत् तत्र दूरात् हुते च इत्यत्र प्लुतसंज्ञा भवति इति दृष्टं। पुनः तत्र ईदुदे द्विवचनं प्रगृह्यम् इत्यनेन प्रगृह्यसंज्ञा अपि भवति। पुनः प्रगृह्यसंज्ञायां तत्र 9 सूत्राणि भवन्ति। 9 तत्र 5 सूत्राणि एव अस्माकं पाठ्यक्रमे सन्ति इति कारणेन तानि एव वयं पठामः। तत्र एकं सूत्रम् अस्माभिः अधीतम्, अपराणि वयम् अग्रे पश्यामः। अदसोमात् निपात एकाचनाङ् ओत् सम्बुद्धो शाकल्यस्य एतावनार्षे इत्येतत्। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।